यस्मरेत्पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचि। ॐ पुण्डरीकाक्षः पुनातो। ॐ पुण्डरीकाक्षः पुनातो। पुनात पुण्डरीकाक्षः। जललाटे स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। विश्वेशं माधवं दण्डें दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां वक्रतुण्डमहाकायः सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गरुं भानं ब्रह्म विष्णु महेश्वर सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये। स्वस्ति श्रीमन्महागणाधिपतये नमः। मङ्गलमूर्तये नमः। मङ्गलमन्त्रान् समर्पयामि। दक्षिणहस्ते जलाक्षद्रव्यं चादाय सङ्कल्पः कुर्यात्। और अपना अपना संकल्प अपनी मनोकामना। हरि हरि। ओम विष्णोर्विष्णोर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोरात्मया प्रवर्तमानस्य अद्य श्री ब्रह्मणो हनि अद्य द्वितीयपरार्धे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कले प्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्तैकदेशान्तर्गत पुण्य पवित्र क्षेत्रे अभिमुक्त वाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टक विराजिते भगवती भागीरथ्याः उत्तरवाहिन्याः पश्चिमदिग्भागे अस्मिन् वर्षे श्री सूर्य प्रभवादिनाम षष्ठी संवत्सराणां मध्ये कालयुक्तनाम संवत्सरे सौम्यायने सौम्यगोलयोः महामङ्गलव्रतवासोत्तमे मासे आषाढमासे कृष्णपक्षे कृष्णपक्ष्यायां द्वितीयायां शुभपुण्यतिथौ भृगुवासरान्वितायां शुभनक्षत्रे शुभकरणे शुभयोगे शुभराशि स्थिते श्री सूर्ये शुभराशि स्थिते श्री चन्द्रे शुभराशि स्थिते श्री देवराजगुरौ शेषेषु ग्रहेषु उपग्रहेषु यथा यथा राशि स्थानं स्थितेषु एवं सत्सु ग्रह गुणगण विशेष विशिष्टायां शुभ पुण्यतिथौ शुभ वेलायां स्वस्वनाम गोत्रधेयः अहम आत्मनः सर्वारिष्टनिरसनपूर्वक श्रुतिः स्मृति प्राणोक्त फलप्राप्त्यर्थं कायिक वाचिक मानसिक सांसर्गिक। ज्ञाता सकल दोष शमनार्थं विशेषतः भगवते भागीरथ्यैः कृपाकटाक्ष प्राप्त्यर्थम् अद्य दिवसे सायंकालीन वेलायां भगवते गंगादेव्यैः पूजनार्चन पश्चात् नाम गोत्राय सप्त ब्राह्मण द्वारा भगवते भागीरथ्यैः महा आरते करिष्ये तथा च ब्राह्मण द्वारा कारयिष्ये। ॐ वाजग्रतो दो तदुसुतस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिव सङ्कल्पस्तु। सङ्कल्प सिद्धिरस्तु शुभं भवतु सङ्कल्पः सत्यं भवतु सङ्कल्पः। हस्ते गन्धाक्षतं कृत्वा ध्यानम्। ॐ गणानां गणपति गं हवामहे प्रियाणां त्वा प्रियपति गं हवामहे निधि त्वा निधिपति गं हवामहे वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम अम्बे अम्बिके बालिके नमानैतिकसनातसस्वाहा सुभद्रिकां नमः सम्भवाय च मयोद्भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। गन्धाक्षते गन्धाक्षतं बिल्वपत्रं समर्पयामि समर्चनं देवस्वा प्रसवेऽस्विनोर्बाहुभ्यां भूष्णो हस्ताभ्यां मा त्वां गन्धर्वा अघनस्त्वामेन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वान् लक्ष्मा अक्षण्णमेव दन्तयव प्रिया अदुःखता अस्तोखत स्वभानवो विप्राणविष्ठायाम तेजो जान्वेन्द्रते प्रतिमो दध्वं भगवतेः प्रशोभरेः अस्वा इव सजित्वरेर्विरुधा रश्नवः काण्डात् काण्डात् प्ररोहन्ति परुखः परुखस्परे एवानो दुर्वे व्रतसहस्रेण तेन च नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अन्याय च नाभ्या आशीदन्तरिक्षगुं शीर्ष्णोद्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्। नैवेद्यं निवेदयामि नैवेद्यान्तयाचमनीयं जलं समर्पयामि पञ्चकास्मुद्रां प्रदर्शयेतारार्थिकं प्रज्वालय ज्वालामालिन्ये नमः हेमरत्नेश्वर्ये नमः। जले ज्वालास्थले ज्वाला ज्वाला पर्वतमस्तके त्रैलोक्यव्यापरे ज्वाला ज्वाला देवे नमोऽस्तु ते। मा इदगुं हविः प्रजननं मे अस्तु दशवीरगुं सर्वगणगुं स्वस्ताये आत्मसने प्रजासने पशुसने लोकसन्यभयसने अग्नेः प्रजां बहुलां मे करोत्पन्नं पयोरेतो असमासुहत्ता। आरार्तिकं समर्पयामि हस्तौ प्रक्षालनं मन्त्रपुष्पाञ्जले देवस्थाने धर्माणि प्रथमन्यासन्नाते अनाकं महिमानः सचन्दयपूरवे साध्याः सन्ति देवा। नानासुगन्धपुष्पाणि यथा भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणा परमेश्वरी। सुमन सुगन्धित सुमनलयः सुमन सुबुद्धि विचार पुष्पाञ्जलि अर्पण करो हे मात करो स्वीकार। प्रार्थना पूर्वक अनंतानंद कोटि नमस्कारान्। मंत्रपुष्पांजलिं समर्पयामि नमस्करोमि। प्रेम से बोलिए विघ्नहर्ता गणेश भगवान के जय हो। गौरी मैया के जय हो। गंगा मैया के जय हो। अन्नपूर्णा मैया के जगच्चंडी भगवती दुर्गा मैया के जय हो। संकट मोचन हनुमान जी महाराज के जय हो। श्री राघवेंद्र सरकार के जय हो। अयोध्या धाम के जय हो। सम्राट स्वामी श्री कृपात्री जी महाराज के जय हो। बाबा विश्वनाथ के जय हो। पार्वती पतये।